इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः नरेन्द्रदत्तः सेमवालः। आदौ मुख्यवार्ताः। केन्द्रीय मन्त्रिमण्डलेन प्रधानमन्त्री किसान सम्पदा योजनायाः कृते विंशत्यधिक 500 परिव्ययस्य अनुमोदनं कृतमस्ति। केन्द्रीय वाणिज्योद्योगमन्त्री पीयूष गोयलः अकथयत् यत् सर्वकारः भारतीय वस्तुषु अमेरिकया प्रख्यापितस्य 25% शुल्कस्य प्रभावस्य आकलनं करोति। सहैव भारतस्य हिताय यथोचितं निर्णयाः स्वीकरिष्यन्ते। एनआईए इति विशिष्ट न्यायालयेन अद्य 2008 मालेगांव विस्फोट प्रकरणे भाजपादलस्य पूर्वसदस्या प्रज्ञासिंह ठाकुरः, लेफ्टिनेंट कर्नल प्रसाद पुरोहितः, अन्ये च सर्वे 7 अभियुक्ताः दोषमुक्ताः कृताः। ऋतुविज्ञान विभागः अद्य असम मेघालय प्रदेशयोः अत्यधिकवर्षायाः पूर्वानुमानं प्रकटीकृतवान्। अपि च लंदन नगरस्य ओवल क्रीडाङ्गणे भारत इंग्लैंड दलयोर्मध्ये अन्तिमा टेस्ट क्रीडा प्रचलति। अथ वार्ताः विस्तरेण। केन्द्रीय मन्त्रिमण्डलेन 15तमस्य वित्तायोगचक्रस्य कालखण्डे प्रचलितायाः प्रधानमन्त्री किसान सम्पदा योजना इति केन्द्रीय क्षेत्र योजनायाः कृते 20,901 कोटिरूप्यकाणाम् अतिरिक्तव्ययेन सह 20,506 कोटिरूप्यकाणां परिव्ययस्य अनुमोदनं कृतमस्ति। आज के इस कैबिनेट के फैसले में भाषमाणः सूचना प्रसारण मन्त्री अश्विनी वैष्णवः अवदत् यत् एकीकृत शीत श्रृंखला तथा मूल्यवर्धन अवसंरचनायाः अन्तर्गतं 50 बहुत्पाद खाद्य विकिरण घटकानां स्थापनार्थं 1,000 कोटि रूप्यकाणां साहाय्यम् अनुमोदितम् अस्ति। आज के इस कैबिनेट के फैसले में प्रधानमंत्री कृषि संपदा योजना का आउटले बढ़ा के 6,520 करोड़ किया गया और नए इरेडिएशन यूनिट्स और फूड टेस्टिंग लैब्स 50 इरेडिएशन यूनिट्स एंड 100 फूड टेस्टिंग लैब्स के लिए 1,000 करोड़ रुपीस का अलग से प्रावधान किया गया। प्रधानमंत्री किसान सम्मान निधि इत्यस्याः योजनायाः 20तमा निधिः कृषकेभ्यः शनिवासरं प्रदास्यते। अस्मिन् विषये कृषि कृषक कल्याण मन्त्रिणः शिवराज सिंह चौहान इत्यस्य आध्यक्ष्ये ह्यः नवदिल्ल्याम् उच्चस्तरीयोपवेशनम् अभवत्। सभायां कार्यक्रमस्य सज्जायाः समीक्षा कृता तथा च अधिकातिकेभ्यः कृषकेभ्यः योजनायाः अस्याः लाभः प्रयच्छेत् इति सुनिश्चितम् अभवत्। अस्य कार्यक्रमस्य शुभारम्भः उत्तरप्रदेशस्य वाराणसी जनपदे प्रधानमन्त्रिणः नरेन्द्रमोदिनः नेतृत्वे भविष्यति। सभायां श्री चौहानः राष्ट्रिय राज्यमण्डल ग्रामस्तराणां कृषकान् अनेन कार्यक्रमेण सह योजयितुम् अधिकारिभ्यः निर्देशं दत्तवान्। प्रधानमंत्री श्रीमान नरेंद्र मोदी जी 2 अगस्त को ठीक 11 बजे प्रधानमंत्री किसान सम्मान निधि की राशि आपके खाते में डालने वाले। इस अवसर पर वो जुड़कर आपसे बात भी करेंगे। कार्यक्रम आपके गांव में भी होगा, सभी कृषि विज्ञान केंद्रों पर होगा, आईसीआर के संस्थानों में होगा, एग्रीकल्चर यूनिवर्सिटीज में होगा, मंडियों में होगा, पैक्स के मुख्यालय पर होगा। और इसलिए मेरी आप सबसे प्रार्थना है, आप प्रधानमंत्री जी के किसी न किसी कार्यक्रम से जरूर जुड़िए। बिहारे मतदातृसूच्याः विशिष्ट गहन संशोधने चर्चायाः याचनाम् अधिकृत्य विपक्षिदलानां विरोध प्रदर्शनानन्तरम् अद्य द्वयोः सदनयोः कार्याचरणस्य स्थगनं बहुवारं सञ्जातम्। लोकसभा द्विवारं, राज्यसभा च त्रिवारं स्थगिते जाते। अन्ते च एते पूर्णदिवसाय स्थगिते। द्वितीय स्थगनानन्तरं यदा लोकसभायाः उपवेशनं सायं 4 अभवत् तदा केन्द्रीय वाणिज्योद्योगमन्त्री पीयूष गोयलः अकथयत् यत् सर्वकारः भारतीय वस्तुषु अमेरिकया प्रख्यापितस्य 25% शुल्कस्य प्रभावस्य आकलनं करोति। सः प्रोक्तवान् यत् देशः राष्ट्रियहितानां रक्षायै सर्वानपि आवश्यकान् पदक्षेपान् उत्थापयिष्यति। सहैव कृषकैः, उद्यमिभिः, उद्योगनिकायैः सर्वैः हितधारकैः च सह परामर्शं करिष्यति। श्री गोयलस्य वक्तव्यानन्तरम् अपि विरोध प्रदर्शनानि उद्दिश्य सदनं पूर्णदिवसाय स्थगितम् अभवत्। संस्कृत वार्तायाः संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः www.newsonair.gov.in वेबसाइट इत्यत्र अथ न्यूज ऑन एआईआर मोबाइल ऐप इत्यत्र अपि उपलब्धो भविष्यति।
मुम्बय्याः एनआईए इति विशिष्टन्यायालयेन अद्य अष्टाधिक-द्विसहस्रतमाब्दे मालेगांव विस्फोटप्रकरणे भाजपादलस्य पूर्वसदस्या प्रज्ञासिंह ठाकुरः, लेफ्टिनेंट कर्नल प्रसाद पुरोहितः, अन्ये च सर्वे 7 अभियुक्ताः दोषमुक्ताः कृताः। एनआईए इति विशिष्टन्यायालयः स्वकीये निर्णये अवदत् यत् अभियोजनपक्षः प्रकरणं निरूपयितुम् असफलः अभवत्, तथा च अभियुक्ताः संशयस्य लाभाय योग्याः सन्ति। न्यायालयः अवदत् यत् यूएपीए इति असंवैधानिक क्रियाकलाप निवारण अधिनियमस्य उपबन्धाः अस्मिन् प्रकरणे न उपयुज्यन्ते। न्यायालयेन महाराष्ट्र सर्वकाराय अपि निर्देशः दत्तः यत् मृतानां प्रत्येकस्मै परिवाराय 2 लक्षरूप्यकाणां क्षतिपूर्तिराशिः प्रदातव्या, अपि च घटनायां व्रणितेभ्यः 50,000 रूप्यकाणां क्षतिपूर्तिराशिः दातव्या। अवधेयं यत् अष्टाधिक-द्विसहस्रतमाब्दे सितम्बर मासस्य 29 दिनाङ्के मालेगांव इत्यत्र मस्जिदस्य समीपे मोटरसाइकल यानेन बद्धस्य विस्फोटकयन्त्रस्य विस्फोटनेन 6 जनाः मारिताः, 95 जनाः च व्रणिताः अभवन्। वार्ताहरैः सह वार्तां कुर्वन् अभियुक्तस्य अधिवक्ता रंजीत नायरः इत्यसौ अवदत् यत् अभियोजनपक्षः अभियुक्तस्य विरुद्धम् आरोपाणां निरूपणे असफलः अभवत्। कोर्ट के सीधे से ऑब्जर्वेशन ये है कि आरोपी के खिलाफ सबूत नहीं दाखिल कर पाई प्रोसिक्यूशन, इस वजह से कोर्ट ने निर्दोष मुक्तता कर दिया है। हमारे पास किसी भी एक्यूज के पास में किसी भी बॉम्ब के किंवा ट्रेसेस नहीं रिकवर हुए। उपसेनाध्यक्षः लेफ्टिनेंट जनरल एनएस राजा सुब्रमणी अद्य स्वकीयात् पदात् सेवानिवृत्तः अभवत्। सेवावसानं प्राप्य सः 39 वर्षाणि यावत् विस्तृतं सुप्रसिद्धं सैन्यजीवनं चिह्नितम् अकरोत्। सैन्यगणवेशे श्री सुब्रमण्यस्य विशिष्टयात्रा राष्ट्रिय रक्षा अकादम्याम् आरब्धा। सः 85-100 वर्षे दिसम्बर मासे द गढ़वाल राइफल्स् इत्यस्मिन् नियुक्तः अभवत्। ऋतुविज्ञान विभागः अद्य असम मेघालय प्रदेशयोः अत्यधिकवर्षायाः पूर्वानुमानं प्रकटीकृतवान्। आगामिषु 6-7 दिवसेषु पूर्वोत्तर भारते प्रचण्डवृष्टेः विभागेन नारंगवर्णीया सञ्चेतना प्रदत्ता अस्ति। एतदतिरिच्य अद्य राजस्थानस्य उपरि प्रचण्डवृष्टाः नारंगवर्णिकी सञ्चेतना अपि प्रदत्ता अस्ति। आकाशवाणी समाचारः इत्यनेन सह वार्तालापं कुर्वन् विभागस्य वरिष्ठः वैज्ञानिकः आरके जेनामणि अवदत् यत् आगामिषु दिनेषु पूर्वोत्तर प्रदेशे तीव्रवृष्टिः भवितुम् अर्हति। राजस्थान मध्यप्रदेशयोः वर्षा श्वारभ्य न्यूनी भविष्यति। Heavy to very heavy rainfall continuing mainly over Rajasthan, and we have issued orange color warning for Rajasthan mainly. The heavy rainfall activity will continue over Western Himalayan region on today and also next 3 days. Heavy rainfall will continue over Eastern India. In Delhi NCR, the light rainfall will continue actually, light to moderate, and then reduce from tomorrow onward. अद्य राष्ट्रं स्वस्मै महते क्रान्तिकारिणे स्वातन्त्र्य योद्धृणे हुतात्मने उधम सिंह इत्यस्मै तस्य 86तमस्य बलिदान दिवसस्य अवसरे श्रद्धाञ्जलिम् अर्पयति। प्रधानमन्त्री नरेन्द्रमोदी भारतमातुः अमरपुत्राय श्रद्धाञ्जलिम् अयच्छत्। तस्य देशभक्तेः शौर्यस्य च कथाः देशवासिनां कृते सर्वदा प्रेरणास्रोतांसि भविष्यन्ति इति अपि अकथयत्। प्रधानमन्त्रिणा नरेन्द्रमोदिना संयुक्त अरब अमीरात इत्यस्य राष्ट्रपतिना शेख मोहम्मद बिन जायद अल नाहयान इत्यनेन सह दूरभाषयन्त्रेण संवादः कृतः। एकस्मिन् वक्तव्ये प्रधानमन्त्री कार्यालयः अवदत् यत् उभौ नेतारौ भारत यूएई देशयोः मध्ये द्विपाक्षिक व्यापार सामरिक सहभागित्वस्य सुदृढीकरणाय परस्पर प्रतिबद्धतां पुनः सुदृढीकृतवन्तौ। सः अवदत् यत् तौ द्विपाक्षिक सहयोगस्य विविध क्षेत्रेषु कृतानाम् उल्लेखनीय प्रगतीनां सकारात्मक रूपेण मूल्यांकनं कृतवन्तौ, अपि च द्वयोः देशयोः जनानां परस्पर लाभाय सहयोगं विकसितुं सुदृढं कर्तुं च बलं प्रायच्छताम्। फिलीपीन्स देशस्य राष्ट्रपतिः फर्डिनेण्ड आर मार्कोस इत्येषः अगस्त मासस्य 4 दिनाङ्कात् भारतस्य 5 दिवसीयायां राजकीय यात्रायां भविष्यति। मार्कोस इत्यनेन सह फिलीपीन्स देशस्य प्रथम महिला लुइस अर्नेटा मार्कोस तथा च उच्चस्तरीय प्रतिनिधिमण्डलम् अपि आगमिष्यति, यस्मिन् मन्त्रिमण्डलस्य अनेके मन्त्रिणः वरिष्ठाधिकारिणी च भविष्यन्ति। क्रिकेट क्रीडायां भारतेन लन्दनस्य ओवल क्रीडाङ्गणे पञ्चक्रीडाभूतायाः एण्डरसन तेन्दुलकर टेस्ट श्रृंखलायाः अन्तिमस्य निर्णायक द्वन्द्वस्य प्रथमदिने इंग्लैण्ड दलं विरुध्य भोजनावकाशं यावत् द्वयोः क्रीडकयोः हानौ 270 धावनाङ्काः समर्जिताः। पूर्वम् इंग्लैण्ड दलेन पणकं विजित्य क्षेत्ररक्षणस्य विकल्पः स्वीकृतः। इति वार्ताः।